अभिवादे अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। कोलकाता नगरे प्रशिक्षणपरायाः चिकित्सकायाः हत्यायाः बलात्कारस्य च घटनायाः अन्वेषणार्थम् अद्य प्रभृति सिद्धं केन्द्रीयान्वेषणाभिकरणम्। अपरत्र फोर्ड इत्यस्य प्रतिनिधिमण्डलं केन्द्रीयस्वास्थ्यमन्त्रिणं जेपी नड्डा इत्येतं सम्मिल्य कार्यावरोधं स्थगितवत्। केन्द्रीय गृहसचिवेन अजय भल्ला इत्येतेन सह निर्वाचनायोगस्य समुपवेशनम् अद्य। जम्मूकाश्मीरे निर्वाचनसज्जतामभिलक्ष्य सुरक्षाव्यवस्था। एतस्मिन् विषये भवेत् विशिष्टा हि चर्चा। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः 78तमस्य स्वातन्त्र्यदिवसस्य पूर्वसन्ध्यावसरे अद्य देशवासिनः सम्बोधयेत्। श्वः सम्पूर्णे देशे अपि आचरितं स्यात् स्वातन्त्र्यपर्व। उच्चतमन्यायालये अरविन्द केजरीवालस्य निगडनादेशविरुद्धां याचिकाम् अभिलक्ष्य वादश्रवणम् अद्य। दिल्ल्याः मुख्यमन्त्रिणा तावत् केन्द्रीयान्वीक्षणाभिकरणस्य निगडनम् अवैधम् उक्तम्। मल्लस्पर्धायां विनेश फोगाट इत्येतया सम्बद्धे प्रकरणे पुनः प्रतीक्षा वर्धिता। रजतपदकस्य याचनामभिलक्ष्य निर्णयः तावत् तृतीयवारं स्थगितः जातः। कोर्ट ऑफ आर्बिट्रेशन फॉर स्पोर्ट्स इत्येतया संस्थया साम्प्रतम् ऑगस्ट मासस्य 16 दिनाङ्के निर्णयं श्रावयेत्। कोलकाता नगरे प्रशिक्षणपरायाः चिकित्सिकायाः हत्यायाः बलात्कारस्य च घटनायाः सन्दर्भे प्रवर्तमानं विरोधप्रदर्शनं समाप्तिं गतम्। केन्द्रीयमन्त्रिणं जेपी नड्डा इत्येतं सम्मिल्य फेडरेशन ऑफ रेजिडेंट डॉक्टर्स एसोसिएशन फोर्डा इत्यस्य अध्यक्षः अविरल माथुरः उक्तवान् यत् वयं केन्द्रीयमन्त्रिणं जेपी नड्डा इत्येतं तदीये आवासे मिलितवन्तः, अथ स्वीयाः संशोधिताः अपेक्षाः तत्र उपस्थापितवन्तः। सः च नः आश्वस्तं कृतवान् यत् चिकित्सकेभ्यः सुरक्षितं कार्यवातावरणम् उपलब्धं कारयिष्यामः इति। हम लोगों ने मंत्री जी से जो कल अपनी डिमांड्स रखी थी, जैसा हमने अपनी प्रेस रिलीज़ में दी थी, उन्हीं को हमने आज रिफॉर्मुलेट करके वैसी की वैसी ही डिमांड्स हमने मंत्री जी को दी हैं, जिसमें मंत्री जी ने सबसे पहले घटना का संज्ञान लेते हुए घटना की कड़ी निंदा करी है। उन्होंने बताया है कि वो इस चीज़ को मानते हैं कि ये एक डॉक्टर के साथ कभी नहीं होना चाहिए। उन्होंने हमें ये आश्वस्त किया कि वो डॉक्टर्स को सेफ़ वर्किंग एनवायरनमेंट देंगे। हमारी क्योंकि सारी जो मांगें थीं, जैसा हमारी प्रेस रिलीज़ में था, उनको अभी मांग लिया गया है। तो हमें ये सोचते हुए लग रहा है, हम सब ने आपस में डिस्कशन किया है कि एज अ संस्था जो हमारी फोडा है, हम लोग की सारी डिमांड्स मानने की वजह से हम ये स्ट्राइक को अब विराम देंगे, हम इसे कॉल ऑफ करेंगे। ऐषमः वयं स्वातन्त्र्यस्य 78तमं वर्षम् आचरन्तः स्मः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या स्वतन्त्रतादिवसस्य पूर्वसन्ध्यायाम् अद्य राष्ट्रं सम्बोधयेत्। एतत् सम्बोधनम् आकाशवाण्याः सर्वतन्त्रेषु प्रसारितं भवेत्। दूरदर्शनस्य च सर्ववाहिनीषु पूर्वं हिन्दीभाषया तदनन्तरं च आङ्ग्लभाषया एतत् प्रसारितं स्यात्। दूरदर्शने हिन्द्याङ्ग्लभाषयोः सम्बोधनस्य प्रसारणस्य अनन्तरं क्षेत्रीयवाहिनीषु एतस्य प्रसारणं करिष्यते। आकाशवाणीद्वारा क्षेत्रीयकेन्द्रेभ्यः रात्रौ 9:30 एतस्य सम्बोधनस्य क्षेत्रीयभाषासंस्करणानि अपि प्रसारितानि भवेयुः। राजधान्यां दिल्ल्यां स्वातन्त्र्यदिवससज्जताः सवेगं प्रवर्तमानाः सन्ति। स्वातन्त्र्यदिवसमालक्ष्य दिल्लीस्थे रक्तदुर्गे सेनाद्वारा पथसञ्चलनम् अन्य सांस्कृतिककार्यक्रमाणां च पूर्वाभ्यासः कृतः। भारतम् ऐषमः स्वीयम् 78तमं स्वातन्त्र्यदिवसम् आचरिष्यति। मञ्चतः प्रधानमन्त्री नरेन्द्रमोदी देशं सम्बोधयिष्यति, अथ राष्ट्रियध्वजम् अपि उत्तोलयिष्यति। एतस्मिन् क्रमे रक्तदुर्गे सज्जता क्रियमाणा अस्ति। सुरक्षा व्यवस्था अपि तत्र सुदृढ़ा कृता अस्ति। दिल्ल्यां मन्त्रिपदासीना आतिशी इत्यसौ ऑगस्ट मासस्य 15 दिनाङ्के राष्ट्रध्वजं न उत्तोलयितुं शक्नुयात्। दिल्ली प्रशासनस्य सामान्यप्रशासनविभागेन GNCTD इत्येतेन केजरीवालस्य स्थाने आतिशी इत्यसौ स्वातन्त्र्यदिवसावसरे राष्ट्रध्वजं समुत्तोलयेत् इत्येषः हि प्रस्तावः सर्वथा अस्वीकृतः। सामान्य प्रशासन विभागेन अर्थात
GNCTD इत्येतेन मन्त्री गोपालरायः समुत्तरितः यत् मुख्यमन्त्रिणः अरविन्द केजरीवालस्य अतिशी मार्लेना इत्येतदर्थं कल्पितः निर्देशः यत् असौ एव आगस्ट् मासस्य 15 दिनाङ्के राष्ट्रध्वजं समुत्तोलयेत् इति विध्यनुसारम् अमान्यः अस्ति, यस्य प्रवर्तनं न सम्भवति इति। उत्तरे एतदपि विज्ञापितं यत् तिहाड़ कारागृहात् केजरीवालस्य एतादृशः सञ्चारपरः निर्देशः अस्वीकार्यः अथ नियमानाम् उल्लङ्घनम् अस्ति इति। DRDO इत्येतेन अर्थात् रक्षानुसन्धान विकास संघटनेन अनतिचिरं राजस्थानस्य जैसलमेर क्षेत्रे फील्ड फायरिंग रेंज इत्यत्र नाम लक्ष्यवेधाद्यर्थं प्रशिक्षणपरे केन्द्रे अधिभारं निर्मितस्य मानवेन वहनयोग्यस्य टैंक प्रतिरोधकस्य मार्गनिर्दिष्टस्य विशिष्टक्षेपणास्त्रस्य सफलतया परीक्षणं कृतम्। क्षेपणास्त्रं हि एतद् विशेषतः भारतीयसेनायाः पदातिसेनार्थम् अथ पैराशूट इत्येतेन अन्विताभ्यः विशिष्टसैन्यबलार्थं समुपकल्पितमस्ति। आधुनिकप्रविध्यादिभिः अन्वितस्य एतस्य क्षेपणास्त्रस्य सफलं परीक्षणं भारतस्य रक्षाप्रणाल्याः विकासक्रमे आत्मनिर्भरताप्राप्तिरूपेण समाहात्म्यं दृश्यमानमस्ति। उच्चतमन्यायालये अरविन्द केजरीवालस्य निगडनादेशविरुद्धां याचिकाम् अभिलक्ष्य वादश्रवणम् अद्य भवेत्। न्यायमूर्तेः सूर्यकान्तस्य न्यायमूर्तेः उज्ज्वल भूंया इत्यस्य पीठेन याचिकाम् आश्रित्य वादश्रवणं क्रियेत। ध्यानास्पदमस्ति यत् दिल्ल्याः मुख्यमन्त्रिणा तावत् केन्द्रीयान्वीक्षणाभिकरणस्य निगडनम् अवैधम् उक्तम् अस्ति। हरियाणा राज्ये आगामि विधानसभा निर्वाचनमालक्ष्य निर्वाचन आयोगस्य अधिकारिणः द्विदिवसीये हरियाणा प्रवासे सन्ति। प्रवासस्य प्रथमे दिने मुख्य निर्वाचनायुक्तः राजीवकुमारः, निर्वाचनायुक्तौ ज्ञानेशकुमारः, डॉक्टर सुखबीर सिंह संधुः च राज्य राष्ट्रियस्तरयोः राजनीतिकदलप्रतिनिधिभिः सह उपवेशनं कृतवन्तः। तदनन्तरम् आयोगाधिकारिभिः, मण्डलायुक्तैः, आरक्ष्याधिकारिभिः, जनपदनिर्वाचनाधिकारिभिः सह समीक्षोपवेशनं विधाय निर्वाचनसज्जताः च आलक्ष्य सविस्तरं चर्चितम्। हरियाणा राज्यस्य मुख्य निर्वाचनाधिकारी पंकज अग्रवाल इत्यसौ राज्यस्य मुख्यारक्ष्याधिकारिणा सह निर्वाचनसज्जताविषये विज्ञापितवान्। द्वितीये दिने च आयोगः विविधैः प्रवर्तनसमवायैः सह उपवेशनं कुर्यात्। उत्तरप्रदेशे पश्चिमबंगाले च जातानां नृशंसताप्रकरणानाम् अनन्तरं भाजपा इत्येतद्दलं निरन्तरं विपक्षिदलेषु वाचा प्रहरत् अस्ति। भाजपादलीयः प्रवक्ता सुधांशुः त्रिवेदी ह्यः एतस्मिन् सन्दर्भे उक्तवान् यत् यदा प्रभृति उत्तरप्रदेशे अखिलेश यादवस्य, राहुल गान्धेः च शक्तिः वर्धिता अस्ति तदा प्रभृति अपराधप्रकरणानि अपि वर्धितानि सन्ति इति। वस्तुतः अयोध्या कन्नौज नगरयोः बलात्कारप्रकरणयोः अभियुक्तेषु समाजवादी पार्टी इत्येतस्य दलस्य नेतृनामानि समक्षम् आयान्ति। एतस्मादेव कारणात् उत्तरप्रदेशे राजनीतिपरा चक्रवातस्थितिः अनुभूयमाना अस्ति। समाजवादी पार्टी का तो डीएनए ही क्या है? अपराध और अपराधियों का सहज साथ। ये पूरे उत्तर प्रदेश को पता है कि अपराधियों के हौसले सबसे ज्यादा बुलंद समाजवादी पार्टी के शासनकाल में होते थे। मैं कहना चाहता हूं कि यूपी के जो 2 लड़के हैं, जो चुनाव के समय कहते थे 2 लड़के, उन लड़कों के साथ के जो लोग हैं वो गलती नहीं अपराध कर रहे हैं। और जब से ये 2 लड़कों की ताकत बढ़ी है तब से अपराधियों की हिम्मत और हिमाकत भी उसी अनुपात में बढ़ती हुई नजर आ रही है। भोपालस्थितस्य भारतीय विज्ञान शिक्षानुसंधान संस्थानस्य 11 दीक्षान्तसमारोहः आयोजितं गतः। कार्यक्रमे एतस्मिन् केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या मुख्य अतिथिरूपेण सम्मिलिता अभवत्। समारोहे संस्थानस्य आहत्य 240 छात्रेभ्यः एकीकृत स्नातकोत्तर, स्नातक, स्नातकोत्तर विद्यावारिधि इत्येतेषां पाठ्यक्रमाणाम्
उपाधिपदकानि प्रमाणपत्राणि च प्रदत्तानि। स्वीयसम्बोधने वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या अकथयत् यत् भारताय भवतां ज्ञानं भवतां च अध्ययनम् अपेक्षितमस्ति। छात्राः च वृत्तेः अपेक्षया स्वीयज्ञानाधारेण नवाचारं कुर्युः इत्यपि तया आह्वानं कृतम्। बांग्लादेश हिंदू जागरण मंचेन बांग्लादेशे साम्प्रदायिक हिंसाक्रमणे मृतानां हिंदूनाम् आत्मशान्त्यै चट्टोग्राम इत्यत्र सिक्थवर्तिकां प्रज्वाल्य शान्तियात्रा समाचरिता। अत्रावधौ अतिमात्रं जनाः सहभागं कृतवन्तः। ज्ञातमेव यत् बांग्लादेशे शासनपरिवर्तनाय जाते प्रदर्शने अतिमात्रं हिंसा जाता। तत्र च प्रदर्शनेषु विशिष्य हिन्दुसमुदायम् आलक्ष्य हिंसा कृता आसीत्। अद्य विभाजन विभीषिका दिवसः आचर्यमाणः अस्ति। ध्यातव्यमस्ति यत् अद्य एव स्वातन्त्र्यात् एकदिवसपूर्वमेव अस्मदीयेन राष्ट्रेण विभाजनदंशः अपि सोढः। वस्तुतः एतस्मिन्नेव दिवसे भारतपाकिस्तानयोः विभाजनम् अभिलक्ष्य लक्षशः जनाः सीमक्षेत्रस्य उल्लङ्घनम् आधृत्य विभाजनपरां क्रूरां विभीषिकां सोढवन्तः। तावत् अचिरादेव दिल्ली संस्कृताकादम्या संस्कृतं विशिष्टं कविसम्मेलनम् अनुष्ठितम् आसीत्। यत्र अनेककाव्यगतानां प्रस्तुतीनां क्रमे विभाजनविभीषिकामपि आलक्ष्य विशिष्टः भावसम्भृतः मर्मस्पर्शी च काव्यपाठः श्रुतिङ्गतः। विभाजनविभीषिका क्षतविवर्धिका साम्प्रतम् क्वचित् पदमहो क्वचित् करयुगं क्वचित् जानुनी क्वचित् लुलितमूर्धजं मृतशिरः क्वचित् पञ्जरम् उपद्रवपरायणै रसिभिरेव लूनं वपु विभाजनविभीषिका क्षतविवर्धिका साम्प्रतम् अयः शकटिका श्रुभिरुधिरवर्षणैः पूरिता पणीकृतसुबन्धुता स्वजनता हता विस्मृता अखण्डधरणो विखण्डनरवोऽपि चित्कारजो विभाजनविभीषिका क्षतविवर्धिका साम्प्रतम्। पेरिस ओलम्पिक इत्यत्र विनेश फोगाट इत्यसौ रजतपदकं प्राप्स्यति वा न वा एतदर्थं प्रतीक्षा पुनरपि अस्ति। ज्ञातव्यमस्ति यत् असौ निर्णायकात् द्वन्द्वात् पूर्वमेव तस्याः भारः 100 ग्राममितात् अधिकः जातः आसीत्। ह्यः तावत् रजतपदकस्य याचनामभिलक्ष्य निर्णयः तावत् तृतीयवारं स्थगितः जातः। कोर्ट ऑफ आर्बिट्रेशन फॉर स्पोर्ट्स इत्येतया संस्थया साम्प्रतम् ऑगस्ट मासस्य 16 दिनाङ्के निर्णयः श्रावयिष्यते। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।